चारुजरद्गौरी मानसा सिद्धयोगिनी। वैष्णवी नागभगिनी शैवी नागेश्वरी तथा। जरत्कारुप्रियास्तीका माता विषहरेति च। महाज्ञानयुता चैव सा देवी विश्वपूजिता। अनन्तो वासुकी शेषः पद्मनाभश्च कम्बलः। शङ्खपालो धार्तराष्ट्र स्तक्षको कालियस्तथा। एतानि नवनामानि नागानां च महात्मनां। तस्मिन् विषभयं नास्ति सर्वत्र विजयी भवेत्। ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः। नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्ना सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। रुद्रलोके ये सर्पाः तक्षकप्रमुखास्तथा। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। काण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। ग्रामे वा यदि वारण्ये सर्पा प्रचरन्ति। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः ये सर्पबिलसंस्थिताः। नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्या महाबलाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। प्रसन्ना सन्तु मे सदा। जरत्कारुजरद्गौरी मानसा सिद्धयोगिनी। वैष्णवी नागभगिनी शैवी नागेश्वरी तथा। जरत्कारुप्रियास्तीका माता विषहरेति च। महाज्ञानयुता चैव सा देवी विश्वपूजिता। अनन्तो वासुकी शेषः पद्मनाभश्च कम्बलः। शङ्खपालो धार्तराष्ट्र स्तक्षको कालियस्तथा। एतानि नवनामानि नागानां च महात्मनां। तस्मिन् विषभयं नास्ति सर्वत्र विजयी भवेत्। ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः। नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्ना सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। रुद्रलोके ये सर्पाः तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। काण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। ग्रामे वा यदि वारण्ये सर्पा प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः ये सर्पबिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्या महाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। प्रसन्ना सन्तु मे सदा। जरत्कारु जरद्गौरी मानसा सिद्धयोगिनी वैष्णवी नागभगिनी शैवी नागेश्वरी तथा जरत्कारुप्रियास्तीका माता विषहरेति च महाज्ञानयुता चैव सा देवी विश्वपूजिता। अनन्तो वासुकी शेषः पद्मनाभश्च कम्बलः शङ्खपालो धार्तराष्ट्र स्तक्षको कालियस्तथा। एतानि नवनामानि नागानां च महात्मनां तस्मिन् विषभयं नास्ति सर्वत्र विजयी भवेत्। ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्ना सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। रुद्रलोके ये सर्पाः तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। काण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः। प्रसन्ना सन्तु मे सदा। प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। ग्रामे वा यदि वारण्ये सर्पा प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः ये सर्पबिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्या महाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। प्रसन्ना सन्तु मे सदा। जरत्कारु जरद्गौरी मानसा सिद्धयोगिनी वैष्णवी नागभगिनी शैवी नागेश्वरी तथा। जरत्कारु प्रियास्तीका माता विषहरेति च महाज्ञानयुता चैव सा देवी विश्वपूजिता। अनन्तो वासुकी शेषः पद्मनाभश्च कम्बलः शङ्खपालो धार्तराष्ट्र स्तक्षको कालियस्तथा। एतानि नवनामानि नागानां च महात्मनां तस्मिन् विषभयं नास्ति सर्वत्र विजयी भवेत्। ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्ना सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। रुद्रलोके ये सर्पाः तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। काण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। ग्रामे वा यदि वारण्ये सर्पा प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः ये सर्पबिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्या महाबलाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा, प्रसन्ना सन्तु मे सदा। जरत्कारु जरद्गौरी मानसा सिद्धयोगिनी वैष्णवी नागभगिनी शैवी नागेश्वरी तथा। जरत्कारु प्रियास्तीका माता विषहरेति च महाज्ञानयुता चैव सा देवी विश्वपूजिता। अनन्तो वासुकी शेषः पद्मनाभश्च कम्बलः शङ्खपालो धार्तराष्ट्र स्तक्षको कालियस्तथा। एतानि नवनामानि नागानां च महात्मनां तस्मिन् विषभयं नास्ति सर्वत्र विजयी भवेत्। ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्ना सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। रुद्रलोके ये सर्पाः तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। काण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। प्रलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। ग्रामे वा यदि वारण्ये सर्पा प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः ये सर्पबिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्या महाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा, प्रसन्ना सन्तु मे सदा। इति नागभयहर सर्पस्तोत्रं सम्पूर्णम्।